अस्य श्री गरुडकवच स्तोत्र महामंत्रस्य नारद भगवान ऋषिः वैनतीयो देवता अनुष्टुप छन्दः श्री वैनतेय प्रीत्यर्थे जपे विनियोगः। ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सत्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्थनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः पूरु मे पातु उरगिरिः गुल्भौ विष्णुरधः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलिं सदा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। हरिः अस्य श्री गरुडकवच स्तोत्र महामंत्रस्य नारद भगवान ऋषिः वैनतीयो देवता अनुष्टुप छन्दः श्री वैनतेय प्रीत्यर्थे जपे विनियोगः। ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सत्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्थनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः पूरु मे पातु
पातु उरगिरिः गुल्भौ विष्णुरधः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलीं सदा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णं हरिः वो अस्य श्रीगरुडकवचस्तोत्रमहामन्त्रस्य नारद भगवान् ऋषिः वैनतीयो देवता अनुष्टुप् छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्थनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः ऊरु मे पातु उरगिरिः गुल्भौ विष्णुरधः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलीं सदा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णं हरिः वो अस्य श्रीगरुडकवचस्तोत्रमहामन्त्रस्य नारद भगवान् ऋषिः वैनतीयो देवता अनुष्टुप् छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः ललाटे
ते विनीतासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्थनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः पूरो मे पातु उरगिरिः गुल्भौ विष्णुरधः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलीं सदा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम् हरिः वो अस्य श्रीगरुडकवचस्तोत्रमहामन्त्रस्य नारदभगवान् ऋषिः वैनतीयो देवता अनुष्टुप् छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः विनीतासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्थनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः पूरो मे पातु उरगिरिः गुल्भौ विष्णुरधः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलीं सदा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः द्वादशाहं पठेद्यस्तु
मुच्यते सर्वकिल्बिषैः। इति श्री नारद गरुड संवादे गरुड कवचम् संपूर्णम्। हरिः अस्य श्री गरुड कवच स्तोत्र महामंत्रस्य नारद भगवान ऋषिः वैनतीयो देवता अनुष्टुप् छन्दः। श्री वैनतेय प्रीत्यर्थे जपे विनियोगः। ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः। नासिकां पातु सत्पारिः वदनं विष्णुवाहनः। सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। स्थनौ मे विहगः पातु हृदयं पातु सर्पः। नाभिं पातु महातेजाः कटिं मे पातु वायुनः। पूरो मे पातु उरगिरिः गुल्भौ विष्णुरधः सदा। पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलिं सदा। रोमकूपानि मे वीरो त्वचं पातु भयापहा। इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम्। यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति। त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः। द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। हरिः अस्य श्री गरुड कवच स्तोत्र महामंत्रस्य नारद भगवान ऋषिः वैनतीयो देवता अनुष्टुप् छन्दः। श्री वैनतेय प्रीत्यर्थे जपे विनियोगः। ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः। नासिकां पातु सत्पारिः वदनं विष्णुवाहनः। सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। स्थनौ मे विहगः
पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं मे पातु वायुनः ऊरु मे पातु उरगिरिः गुल्भौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलीं सदा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णं हरिः वो अस्य श्री गरुडकवचस्तोत्र महामंत्रस्य नारद भगवान ऋषिः वैनतीयो देवता अनुष्टुप् छन्दः श्री वैनतेय प्रीत्यर्थे जपे विनियोगः ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्थनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं मे पातु वायुनः ऊरु मे पातु उरगिरिः गुल्भौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलीं सदा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णं हरिः वो अस्य श्री गरुडकवचस्तोत्र महामंत्रस्य नारद भगवान ऋषिः वैनतीयो देवता अनुष्टुप् छन्दः श्री वैनतेय प्रीत्यर्थे जपे विनियोगः
नाटे विनीतासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सत्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्थनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः पूरो मे पातु उरगिरिः गुल्भौ विष्णुरधः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलीं सदा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम् हरिः वो अस्य श्रीगरुडकवचस्तोत्रमहामन्त्रस्य नारदभगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः विनीतासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सत्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्थनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः पूरो मे पातु उरगिरिः गुल्भौ विष्णुरधः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलीं सदा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः द्वादशाहं पठेद्यस्तु
मुच्यते सर्वकिल्बिषैः। इति श्री नारद गरुड संवादे गरुड कवचम् संपूर्णम्। हरिः अस्य श्री गरुड कवच स्तोत्र महामंत्रस्य नारद भगवान ऋषिः वैनतीयो देवता अनुष्टुप् छन्दः। श्री वैनतेय प्रीत्यर्थे जपे विनियोगः। ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः। नासिकां पातु सत्पारिः वदनं विष्णुवाहनः। सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। स्थनौ मे विहगः पातु हृदयं पातु सर्पः। नाभिं पातु महातेजाः कटिं मे पातु वायुनः। पूरो मे पातु उरगिरिः गुल्भौ विष्णुरधः सदा। पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलिं सदा। रोमकूपानि मे वीरो त्वचं पातु भयापहा। इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम्। यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति। त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः। द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। हरिः अस्य श्री गरुड कवच स्तोत्र महामंत्रस्य नारद भगवान ऋषिः वैनतीयो देवता अनुष्टुप् छन्दः। श्री वैनतेय प्रीत्यर्थे जपे विनियोगः। ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः। नासिकां पातु सत्पारिः वदनं विष्णुवाहनः। सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। स्थनौ मे विहगः
पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं मे पातु वायुनः ऊरु मे पातु उरगिरिः गुल्भौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलीं सदा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णं हरिः वो अस्य श्रीगरुडकवचस्तोत्रमहामन्त्रस्य नारदभगवान् ऋषिः वैनतीयो देवता अनुष्टुप् छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्थनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं मे पातु वायुनः ऊरु मे पातु उरगिरिः गुल्भौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलीं सदा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णं हरिः वो अस्य श्रीगरुडकवचस्तोत्रमहामन्त्रस्य नारदभगवान् ऋषिः वैनतीयो देवता अनुष्टुप् छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः
ललाटे विनीतासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सत्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्थनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः पूरो मे पातु उरगिरिः गुल्भौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलीं सदा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम् हरिः वो अस्य श्रीगरुडकवचस्तोत्रमहामन्त्रस्य नारदभगवान् ऋषिः वैनतीयो देवता अनुष्टुप् छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः विनीतासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सत्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्थनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः पूरो मे पातु उरगिरिः गुल्भौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलीं सदा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः द्वादशाहं पठेद्यस्तु
मुच्यते सर्वकिल्बिषैः। इति श्री नारद गरुड संवादे गरुड कवचम् संपूर्णम्। हरिः अस्य श्री गरुड कवच स्तोत्र महामंत्रस्य नारद भगवान ऋषिः वैनतीयो देवता अनुष्टुप् छन्दः। श्री वैनतेय प्रीत्यर्थे जपे विनियोगः। लाटे विनीतासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः। नासिकां पातु सर्पारिः वदनं विष्णुवाहनः। सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। स्थनौ मे विहगः पातु हृदयं पातु सर्पः। नाभिं पातु महातेजाः कटिं मे पातु वायुनः। पूरो मे पातु उरगिरिः गुल्भौ विष्णुरधः सदा। पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलिं सदा। रोमकूपानि मे वीरो त्वचं पातु भयापहा। इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम्। यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति। त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः। द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्। हरिः अस्य श्री गरुड कवच स्तोत्र महामंत्रस्य नारद भगवान ऋषिः वैनतीयो देवता अनुष्टुप् छन्दः। श्री वैनतेय प्रीत्यर्थे जपे विनियोगः। लाटे विनीतासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः। नासिकां पातु सर्पारिः वदनं विष्णुवाहनः। सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। स्थनौ मे विहगः
पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं मे पातु वायुनः पूरु मे पातु उरगिरिः गुल्भौ विष्णुरधः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलीं सदा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णं हरिः वो अस्य श्री गरुडकवच स्तोत्र महामंत्रस्य नारद भगवान ऋषिः वैनतीयो देवता अनुष्टुप् छन्दः श्री वैनतेय प्रीत्यर्थे जपे विनियोगः ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्थनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं मे पातु वायुनः पूरु मे पातु उरगिरिः गुल्भौ विष्णुरधः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलीं सदा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णं हरिः वो अस्य श्री गरुडकवच स्तोत्र महामंत्रस्य नारद भगवान ऋषिः वैनतीयो देवता अनुष्टुप् छन्दः श्री वैनतेय प्रीत्यर्थे जपे विनियोगः।
ललाटे विनीतासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्थनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः पूरो मे पातु उरगिरिः गुल्भौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलीं सदा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम् हरिः अस्य श्रीगरुडकवचस्तोत्रमहामन्त्रस्य नारदभगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः विनीतासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्थनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः पूरो मे पातु उरगिरिः गुल्भौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलीं सदा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं
बन्धनात्मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम् हरिः ॐ अस्य श्रीगरुडकवचस्तोत्रमहामन्त्रस्य नारदभगवान् ऋषिः वैनतीयो देवता अनुष्टुप् छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः ॐ शिरो मे गरुडः पातु ललाटे विनितासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः नासिकां पातु सत्पारिः वदनं विष्णुवाहनः सूर्ये तालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्थनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं मे पातु वायुनः पूरो मे पातु उरगिरिः गुल्भौ विष्णुरधः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलीं सदा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदम् यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात्मुच्यते नरः द्वादशाहं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः इति श्रीनारदगरुडसंवादे गरुडकवचं सम्पूर्णम्।